पदमेकं न गच्छेतु पदमेकं न गच्छेतु पदमेकं न गच्छेतु यदि चेच्छुभमात्मनः यदि चेच्छुभमात्मनः यदि चेच्छुभमात्मनः पदमेकं न गच्छेतु पदमेकं न गच्छेतु पदमेकं न गच्छेतु यदि चेच्छुभमात्मनः यदि चेच्छुभमात्मनः यदि चेच्छुभमात्मनः पदमेकं न गच्छेतु यदि चेच्छुभमात्मनः पदमेकं न गच्छेतु यदि चेच्छुभमात्मनः पदमेकं न गच्छेतु यदि चेच्छुभमात्मनः कवचेनावृतो नित्यं कवचेनावृतो नित्यं कवचेनावृतो नित्यं यत्र यत्रैव गच्छति यत्र यत्रैव गच्छति यत्र यत्रैव गच्छति कवचेनावृतो नित्यं कवचेनावृतो नित्यं कवचेनावृतो नित्यं यत्र यत्रैव गच्छति यत्र यत्रैव गच्छति यत्र यत्रैव गच्छति कवचेनावृतो नित्यं यत्र यत्रैव गच्छति कवचेनावृतो नित्यं यत्र यत्रैव गच्छति कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च तत्र तत्रार्थलाभश्च तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः विजयः सर्वकामिकः not sarvakamika. Sarvakamika means what? You are even sarva means everything. It is wholesome everything. Sarvakamika. It is not only for me, for everyone. That is what is wholesome. It is. If it is only for us, it's only for us. It's for everyone. Sarvakamika. Sarvakamika means for everyone it has to do the good. Okay? Sarvajanika, Sarvakamika. Vijayas Sarvakamikah. विजयः सार्वकामिकः विजयः सार्वकामिकः Tatra tatrartha labhascha तत्र तत्रार्थलाभश्च तत्र तत्रार्थलाभश्च Vijayas Sarvakamikah. विजयः सार्वकामिकः विजयः सार्वकामिकः Tatra tatrartha labhascha Vijayas Sarvakamikah. तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः Yam yam chintayate kamam यं यं चिन्तयते कामं यं यं चिन्तयते कामं tam tam prapnoti nischitam. तं तं प्राप्नोति निश्चितं तं तं प्राप्नोति निश्चितं Yam yam chintayate kamam यं यं चिन्तयते कामं यं यं चिन्तयते कामं tam tam prapnoti nischitam. तं तं प्राप्नोति निश्चितं तं तं प्राप्नोति निश्चितं Yam yam chintayate kamam tam tam prapnoti nischitam. यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं Paramaishwaryamatulam परमैश्वर्यमतुलं परमैश्वर्यमतुलं prapsyate bhutale puman. प्राप्स्यते भूतले पुमान् प्राप्स्यते भूतले पुमान् Paramaishwaryamatulam परमैश्वर्यमतुलं परमैश्वर्यमतुलं
प्राप्स्यते भूतले पुमान् प्राप्स्यते भूतले पुमान् प्राप्स्यते भूतले पुमान् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यस् निर्भयो जायते मर्त्यस् निर्भयो जायते मर्त्यस् सङ्ग्रामेष्वपराजितः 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 निर्भयो जायते मर्त्यस् निर्भयो जायते मर्त्यस् निर्भयो जायते मर्त्यस् सङ्ग्रामेष्वपराजितः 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 निर्भयो जायते मर्त्यस् सङ्ग्रामेष्वपराजितः निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्य त्रैलोक्ये तु भवेत् पूज्य त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् कवचेनावृतः पुमान् कवचेनावृतः पुमान् त्रैलोक्ये तु भवेत् पूज्य त्रैलोक्ये तु भवेत् पूज्य त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् कवचेनावृतः पुमान् कवचेनावृतः पुमान् त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्या कवचम् इदं तु देव्या कवचम् इदं तु देव्या कवचम् देवानामपि दुर्लभम् देवानामपि दुर्लभम् देवानामपि दुर्लभम् इदं तु देव्या कवचम् इदं तु देव्या कवचम् इदं तु देव्या कवचम् देवानामपि दुर्लभम् देवानामपि दुर्लभम् देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यम् यः पठेत् प्रयतो नित्यम् यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यं श्रद्धयान्वितः त्रिसन्ध्यं श्रद्धयान्वितः त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् प्रयतो नित्यम् यः पठेत् प्रयतो नित्यम् यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यं श्रद्धयान्वितः त्रिसन्ध्यं श्रद्धयान्वितः त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला भवेत् तस्य दैवी कला भवेत् दैवी कला भवेत् तस्य दैवी कला भवेत् तस्य दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः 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 दैवी कला भवेत् तस्य दैवी कला भवेत् तस्य दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः त्रैलोक्येष्वपराजितः त्रैलोक्येष्वपराजितः
दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षशतं साग्रम् जीवेद् वर्षशतं साग्रम् जीवेद् वर्षशतं साग्रम् अपमृत्यु विवर्जितः अपमृत्यु विवर्जितः अपमृत्यु विवर्जितः जीवेत् वर्षशतं साग्रम् जीवेद् वर्षशतं साग्रम् जीवेद् वर्षशतं साग्रम् अपमृत्यु विवर्जितः अपमृत्यु विवर्जितः अपमृत्यु विवर्जितः मृत्यु if it has to happen for everyone. Apamrityu is something akalam. Akalam when someone dies due to accident or due to murder or anything that can happen. Akala mrityu is something they call it as apamrityu. Okay. Jeevet varshashatam sagram apamrityu vivarjitah. जीवेद् वर्षशतं साग्रम् अपमृत्यु विवर्जितः जीवेद् वर्षशतं साग्रम् अपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे नश्यन्ति व्याधयः सर्वे नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः लूता विस्फोटकादयः लूता विस्फोटकादयः नश्यन्ति व्याधयः सर्वे नश्यन्ति व्याधयः सर्वे नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः लूता विस्फोटकादयः लूता विस्फोटकादयः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः We will first read the first page once before we move on to the next one. Okay. Padam ekam na gacchetu. From that to vivarjitah. Okay. Padam say with me, no problem. Padam ekam na gacchetu yadi chechubhamatmanah kavachena vrito nityam yatra yatraiva gacchati tatra tatrarthalabhascha vijayas sarvakanikah यम यम चिंतयते कामं तम तम प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षशतं साग्रम् अपमृत्यु विवर्जितः. Okay. Now नश्यन्ति व्याधयः सर्वे is over. I will say it one more time. You say the full line one time. Okay. नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव स्थावरं जङ्गमं चैव स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् कृत्रिमं चापि यद्विषम् कृत्रिमं चापि यद्विषम् स्थावरं जङ्गमं चैव स्थावरं जङ्गमं चैव स्थावरं जङ्गमं चैव
कृत्रिमं चापि यद्विषम् कृत्रिमं चापि यद्विषम् कृत्रिमं चापि यद्विषम् अभिस्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम्. One more time repeat it. Stavaram. Krutrimam. Krutrimam. I didn't say kutrimam, no? Krutrimam. I think I was saying it wrong. So one more time you say that one line, that line. Stavaram. स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम्. One more time. Someone is saying krutrimam. Maybe You are saying. I'm getting Krutrimam. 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 Ru solong ya kru. Krutrimam. Rukaram. So one more time you say, no? Because that is not sounding to me correctly till that time. स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम्. स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम्. अभिचाराणि सर्वाणि अभिचाराणि सर्वाणि अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले मन्त्रयन्त्राणि भूतले मन्त्रयन्त्राणि भूतले अभिचाराणि सर्वाणि अभिचाराणि सर्वाणि अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले मन्त्रयन्त्राणि भूतले मन्त्रयन्त्राणि भूतले अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा केचराश्चैव भूचरास्येचराश्चैव भूचराखेचराश्चैव जलजाश्चोपदेशिकाः जलजाश्चोपदेशिकाः जलजाश्चोपदेशिकाः. Mark it there. Deshika has to be Jalajaschopadeshikaah. Okay? Mark between chopa. Bhuchara kecharaschaiva भूचराखेचराश्चैव भूचराखेचराश्चैव जलजाश्चोपदेशिकाः जलजाश्चोपदेशिकाः जलजाश्चोपदेशिकाः. भूचरा खेचराश्चैव जलजाश्चोपदेशिकाः भूचराखेचराश्चैव जलजाश्चोपदेशिकाः भूचराखेचराश्चैव जलजाश्चोपदेशिकाः. सहजाकुलजामाला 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 डाकिनी शाकिनी तथा डाकिनी शाकिनी तथा डाकिनी शाकिनी तथा सहजाकुलजामाला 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 डाकिनी शाकिनी तथा डाकिनी शाकिनी तथा डाकिनी शाकिनी तथा सहजाकुलजामाला डाकिनी शाकिनी तथा सहजाकुलजामाला डाकिनी शाकिनी तथा सहजाकुलजामाला डाकिनी शाकिनी तथा. अंतरिक्षचराघोरा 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 डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः अंतरिक्षचराघोरा अंतरिक्षचराघोरा अंतरिक्षचराघोरा
अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः यक्षगन्धर्वराक्षसाः ग्रहभूतापिशाचाश्च ग्रहभूतपिशाचाश्च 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 यक्षगन्धर्वराक्षसाः यक्षगन्धर्वराक्षसाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः कूष्माण्डा ब्रह्मराक्षसवेताला ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः कूष्माण्डा ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः. You will wonder that Dakini, Shakini, all these things we have seen as the Devadas, like Kushmanda, everybody. But here, Tantric, they are like, Prayoga. They are like for wrong effects, ill effects. They are also Prayoga in the Tantric. That is why Avichara, all these karmas, this Graha Bhuta Pishacha, all these negative aspects of these aspects come on. That is the name. The negative aspects are being Protected. You are protected from the negative aspect of this. No. With the kavacha. No. All this Dakini, Kushmanda, everybody is in the Tantric Upasana. Oh, okay. Even if somebody does Mantrikam, Tantrikam against you, you will be protected. This kind of Tantrikam, you will be protected by reciting the Kavacha. Oh, okay. So This is like, Falashruti of that. What we are doing today is more like a Falashruti. Probably in the 12th chapter we will again see that. But the same thing they are saying, Kavacham, what is the fruit of reciting this Kavacham? Effect of reciting the Kavacham. But in Lalita Sahasranama, this Dakineshwari and That is all yantras, chakras. That is different. That is what I am saying. They are different and these are different. They are Tantric Upasana. They have got this Kushmanda. Okay. Everyone, they have got it in this side also. For the Prayogam. Not the same people, but the names. The same power. It's not the same power. It's a different power. Okay. Two different powers. You are talking about two different powers. Two different powers. Nashyant, when I am explaining this in the next week, I will explain everything. Like line by line, I will recite and I will explain that, how it is. Nashyanti, I have to say the full line, no? Brahma Rakshasa means what? Brahma Rakshasas, who become Brahma Rakshasas? In this world, so many are going to become Brahma Rakshasas in their future Janma because those who killed females. Brahmins, one thing, if they are
they are girls, if they are killed, or like, Kanya. not only Kanya, women are worshipped here in this place. Women are killed. Then you can imagine how the future Rakshasas, Brahma Rakshasas are going to be. Brahma Rakshasa, Vethala is somebody who has had a, like a corpse. It is a corpse. Brahma Rakshasa Vethala Khushmanda Bhairavadayah. Brahma Rakshasa Vetala Kushmanda Bhairavadayah. Brahma Rakshasa Vetala Kushmanda Bhairavadayah. Nashyanti Darshanat Tasya. See, now it is saying Nashyanti. All these people, they will will get destroyed. Whatever they are, the Abhichara Mantram, they do it through them, is destroyed. Nashyanti Darshanat Tasya. Nashyanti Darshanatasya. Nashyanti Darshanatasya. Kavache Hruti Samstithe. Kavache Hrudi Samstite. Kavache Hrudi Samstite. Nashyanti Darshanat Tasya. Nashyanti Darshanatasya. Nashyanti Darshanatasya. Kavache Hrudi Samstithe. Kavache Hrudi Samstite. Kavache Hrudi Samstite. Nashyanti Darshanat Tasya. Kavache Hrudi Samstithe. Nashyanti Darshanatasya. Kavache Hrudi Samstite. Nashyanti Darshanatasya. Kavache Hrudi Samstite. Mano Nadi Bhaved. Mano Nathir Bhaved Ranyas. Mano Natir Bhavedragnyas. Mano Natir Bhavedragnyas. Tejo Vriddhi Karam Param. Tejo Vriddhi Karam Param. Tejo Vriddhi Karam Param. Mano Nathir Bhaved Ranyas. Mano Natir Bhavedragnyas. Mano Natir Bhavedragnyas. Tejo Vriddhi Karam Param. Tejo Vriddhi Karam Param. Tejo Vriddhi Karam Param. Actually, Vriddhi Karam is one word. Tejo Vriddhi Karam Param. Tejo Vriddhi Karam Param. Tejo Vriddhi Karam Param. Mano Nathir Bhaved Ranyas. Tejo Vriddhi Karam Param. Mano Natir Bhavedragnyas. Tejo Vriddhi Karam Param. Mano Natir Bhavedragnyas. Tejo Vriddhi Karam Param. Yashasa Vardhat. Full page, okay. Sorry. Nashyanti Vyadayas Sarve Lota Visfotakadayah. Stavaram Jangamam Chaiva Krutrimam Chapi Yadvisham. Abhicharani Sarvani Mantrayantrani Bhutale. Bhochara Kecharaschaiva Jalajaschopadeshika. Bhochara Kecharaschaiva Jalajaschopadeshika. Sahaja Kulajamala Dakini Shakini Tatha. Antariksha Ghora Dakinyascha Mahabala. Grahabhuta Pishachascha Yaksha Gandharva Rakshasaha. Brahma Rakshasa Vethala Kushmanda Bhairavadayah. Nashyanti Darshanat Tasya. Kavache Hrudi Samstite. Mano Nadir Bhaved Ranyas. Tejo Vriddhi Karam Param. Yashasa Vardate Sopi. Yashasa Vardate Sopi. Yashasa Vardate Sopi. Kirti Mandita Bhutale. Kirti Mandita Bhutale.
कीर्तिमण्डितभूतले यशसा वर्धते सोऽपि यशसा वर्धते सोऽपि यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले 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 यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं जपेत् सप्तशतीं चण्डीं जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा कृत्वा तु कवचं पुरा कृत्वा तु कवचं पुरा जपेत् सप्तशतीं चण्डीं जपेत् सप्तशतीं चण्डीं जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा कृत्वा तु कवचं पुरा कृत्वा तु कवचं पुरा जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते यावद्भूमण्डलं धत्ते यावद्भूमण्डलं धत्ते திருப்பி சொல்லுங்க यावद्भूमण्डलं धत्ते यावद्भूमण्डलं धत्ते यावद्भूमण्डलं धत्ते सशैलवनकाननं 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 यावद्भूमण्डलं धत्ते यावद्भूमण्डलं धत्ते यावद्भूमण्डलं धत्ते सशैलवनकाननं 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 यावद्भूमण्डलं धत्ते सशैलवनकाननं यावद्भूमण्डलं धत्ते सशैलवनकाननं यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां तावत्तिष्ठति मेदिन्यां तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी सन्ततिः पुत्रपौत्रिकी सन्ततिः पुत्रपौत्रिकी That is what we all talk for the Lokakshema. To what extent we can see, that extent in this world, all the santati, every lineage with the sons and grandsons, granddaughter, everyone, dehante paramam sthanam. They all had to, have the good saukyam. You don't pray only for yourself. That is the beauty of this Hinduism. Like you pray for everyone. Tavat tishtati medhinyam. तावत् तिष्ठति मेदिन्यां तावत् तिष्ठति मेदिन्यां Santatif putra pautriki. सन्ततिः पुत्रपौत्रिकी सन्ततिः पुत्रपौत्रिकी Tavat tishtati medhinyam santatif putra pautriki. तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी Dehante paramam sthanam. देहान्ते परमं स्थानं देहान्ते परमं स्थानं Yatsurairapi durlabham. यत्सुरैरपि दुर्लभं यत्सुरैरपि दुर्लभम् That is we have to reach the sthanam position which is even difficult for celestial to reach. That is what is saying. Dehante paramam sthanam. देहान्ते परमं स्थानं देहान्ते
देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् यत्सुरैरपि दुर्लभं यत्सुरैरपि दुर्लभम् देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् प्राप्नोति पुरुषो नित्यं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः महामाया प्रसादतः महामाया प्रसादतः प्राप्नोति पुरुषो नित्यम् प्राप्नोति पुरुषो नित्यं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः महामाया प्रसादतः महामाया प्रसादतः प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपम् लभते परमं रूपं लभते परमं रूपं शिवेन सह मोदते शिवेन सह मोदते शिवेन सह मोदते लभते परमं रूपम् लभते परमं रूपं लभते परमं रूपं शिवेन सह मोदते शिवेन सह मोदते शिवेन सह मोदते लभते परमं रूपं शिवेन सह मोदते लभते परमं रूपं शिवेन सह मोदते लभते परमं रूपं शिवेन सह मोदते ॐ इति देव्या कवचं सम्पूर्णम् इति देव्या कवचं सम्पूर्णम् Okay, this page you have to say that. Yashase vartade sopi. Yashasa vartade sopi. Yeah. Yes. Yashas vartade sopi kirti mandita bhutale japet saptashatim chandim कृत्वा तु कवचं पुरा यावद् भूमण्डलं दत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ इति देव्या कवचं सम्पूर्णम् I will recite the entire whatever we learned it today. Okay. पदमेकं न गच्छेतु यदि चेजुबमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षशतं शाघ्रम् अपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः
स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा केचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानो नतिर्भवेत्रान्यस्तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं दत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते। ॐ इति देव्या कवचं सम्पूर्णम्। We have started and finished the kavacham. I'm so happy. Like, you can recite the complete thing, no? Now, even when I'm away, you can recite the complete. Gurubhyo Namah.